नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः 13तमः श्लोकः अहमत्र पठामि। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन् न कारयन्। अथ श्लोकस्य पदच्छेदः। सर्वकर्माणि मनसा सन्न्यस्य आस्ते सुखं वशी नवद्वारे पुरे देहि न एव कुर्वन् न कारयन्। अनन्तरं श्लोकस्य अन्वयः। वशी देहि सर्वकर्माणि मनसा सन्न्यस्य नवद्वारपुरे न कुर्वन् न कारयन् एव सुखम् आस्ते। अन्ते श्लोकस्य सारांशश्च। स्वेन्द्रियवशगः जितेन्द्रियः मनसा सर्वाणि कर्माणि परित्यज्य शरीरस्य नवपुरे अकुर्वन् अकारयन् च सुखं शेदे। इति श्लोकस्य सारांशः। धन्यवादः।